गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। उत्थानपातनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्निधराम् अभीष्टा अन्यासु नीतिरिति बर्दुरनातृदासा त्वामेव नित्यमगतिः चरणं कदाभूत्। अङ्गे पितुः सुरुचिपुत्रकमुत्तमं तं दृष्ट्वा तृपः किल सुनीतिसुदोदिरोष्यन् आचिक्षिपे किल शिशुः सुधरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया। त्वन्मोहिते पितरि पश्यति धारवस्ये दूरं दुरुक्तिनिगतः स कतो निजाम्भां स्वाभि स्वकर्म कदि सन्तरणाय पुंसां त्वत्पादमेव चरणं शिशवे शशंस। आकर्ण्यसोऽपि भवदर्शननिश्चितात्मा माणिनिरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिरे निवेदितमन्त्रमार्गः त्वाम् आरराध तपसाद्मधुकाननान्ते। ताते विषण्णहृदये नगरीं गदेन श्रीनारदेन परिशान्वितचित्तवृत्तौ बालस्त्वदर्पितमनाः क्रमवर्तिदेन निन्ये कठोरतपसा किल पञ्चमासान्। तावत्तपोफलनिरुच्छ्वसिते दिगन्ते देवातितस्त्वमुदयत्करुणार्थचेताः त्वत्रूपचित्रसलिलीन मदे पुरस्तात् आविर्बभूवित विभो गरुडातिरूढः। दर्शन प्रमदभारतरङ्गितं तं दृग्भ्यां निमग्नमिव रूपरसायने ते दुष्टूषमाणमवगम्य कपोलदेशे सम्पृष्टवानसितरेण ददादरेणे। तावत् विबोध विमलं प्रणुवन्नमेनम् आभाषदास्तवमवगम्य तदीयभावं राजं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं त्रिभपतं विनिवृत्तिहीनम्। इत्युषुषि त्वयि गदे नृपनन्दनोऽसौ आनन्दिता किल जनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते कदेशवनमातृतराज्यभारः। यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैसयुक्तनिरतो विरतो मनुक्त्या सान्त्या प्रसन्न हृदयात् धनदादुभेदात् त्वद्भक्तिमेव सुदृढाम् अरुणोन्महात्मा। अन्धे भवत्पुरुषनीतविमानयातो मात्रा समं त्रिभपते मुदितोऽयमास्ते एवं स्वभृत्य जन बालनलोलतिस्त्वं वातालयाधिपनिरुन्धि ममामयौकान्। गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः।